जानकीकान्तस्मरणं जय जय राम राम। श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्र परब्रह्मणे नमः। सर्गः 9 श्लोका नंबर 1। अथ नवमः सर्गः। तस्यालयवरिष्ठस्य मध्ये विमलमायतम् ददर्श भवनश्रेष्ठम् हनुमान् मारुतात्मजः। अर्धयोजनविस्तीर्णमायतं योजनं महत् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम्। मार्गमाणस्तु वैदेहीं सीतामायतलोचनां सर्वतः परिचक्राम हनुमानरिसूदनः। उत्तमं राक्षसावासं हनुमानवलोकयन् आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम्। चतुर्विषाणैर्द्विरदैस्त्रिविषाणैस्तथैव च परिक्षिप्तमसम्बाधम् रक्ष्यमाणमुदायुधैः। राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतम्। तन्नक्रमकराकीर्णम् तिमिङ्गिलझषाकुलम् वायुवेगसमाधूतम् पन्नगैरिव सागरम्। या हि वैश्रवणे लक्ष्मीर्या चन्द्रे हरिवाहने सा रावणगृहे रम्या नित्यमेवानपायिनी। या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वा ऋद्धिरक्षो गृहेष्विह। तस्य हर्म्यस्य मध्यस्थवेश्मचान्यत् सुनिर्मितम् बहुनिर्यूहसंयुक्तम् ददर्श पवनात्मजः। ब्रह्मणोऽर्थे कृतं दिव्यं दिवि यद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितम्। परेण तपसा लेभे यत्कुबेरः पितामहात् कुबेरमोजसा जित्वा लेभे तद्राक्षसेश्वरः। ईहामृगसमायुक्तैः कार्तस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया। मेरुमन्दरसङ्काशैरुल्लिखद्गिरिवाम्बरम् कूटागारैः शुभागारैः सर्वतः समलङ्कृतम्। ज्वलनार्कप्रतीकाशैः सुकृतं विश्वकर्मणा हेमसोपानयुक्तं च चारुप्रवरवेदिकम्। जालवातायनैर्युक्तं काञ्चनैस्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रवरवेदिकम्। विद्रुमेण विचित्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितम्। चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तमादित्यतरुणोपमम्। कूटागारैर्वराकारैर्विविधैः समलङ्कृतम् विमानं पुष्पकं दिव्यमारुरोहमहाकपिः। तत्रस्थः सर्वतो गन्धम् पानभक्ष्यान्नसम्भवम् दिव्यं सम्मूर्च्छितं जिघ्रन् रूपवन्तमिवानिलम्। सगन्धस्तं महासत्त्वं बन्धुर्बन्धुमिवोत्तमम्। इतये हीत्युवाचेव
तत्र यत्र स रावणः ततस्तां प्रस्थितः शालां ददर्श महतीं शिवाम् रावणस्य महाकान्तां कान्तामिव वरस्त्रियं मणिसोपानविकृतां हेमजालविराजितां स्फाटिकैरावृततलां दन्तान्तरितरूपिकां मुक्तावज्रप्रवालैश्च रूप्यचामीकरैरपि विभूषितां मणिस्तम्भैः सुबहुस्तम्भभूषितां समैरुजुभिरत्युच्चैः समन्तात्सु विभूषितैः स्तम्भैः पक्षैरिवात्युच्चैर्दिवं सम्प्रस्थितामिव महत्या कुथयास्तीर्णां पृथिवीलक्षणाङ्कया पृथिवीमिव विस्तीर्णां सराष्ट्रगृहशालिनीं नादितां मत्तविहगैर्दिव्यगन्धाधिवासितां परार्ध्यास्तरणोपेतां रक्षोधिपनिषेवितां धूम्रामगुरुधूपेन विमलां हंसपाण्डुरां पत्रपुष्पोपहारेण कल्माषीमिव सुप्रभां मनसो मोदजननीं वर्णस्यापि प्रसादिनीं तां शोकनाशिनीं दिव्यां श्रियस्सञ्जननीमिव इन्द्रियाणीन्द्रियार्थैस्तु पञ्चभिरुत्तमैः तर्पयामास मातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयमिन्द्रस्यापि पुरी भवेत् सिद्धिर्वेयं परा हि स्यादित्यमन्यत मारुतिः प्रध्यायतैवापश्यत् प्रदीपांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैर्देवनेन पराजितान् दीपानां च प्रकाशेन तेजसा रावणस्य च अर्चिर्भिर्भूषणानां च प्रदीप्तेत्यभ्यतमन्यत ततो पश्यत्कुथासीनं नानावर्णाम्बरस्रजं सहस्रं वरनारीणां नानावेशविभूषितम् परिवृत्तेर्धरात्रे तु पाणनिद्रावशं गतं क्रीडित्वोपरतं रात्रौ प्रसुप्तं बलवत्तदा तत्प्रसुप्तं विरुरुचे निशब्दान्तरभूषितं निशब्दहंसभ्रमरं यथा पद्मवनं महत् तासां संवृतदान्तानि मीलिताक्षीणि मारुतिः अपश्यत् पद्मगन्धीनि वदनानि सुयोषिताम् प्रबुद्धानीव पद्मानि तासां भूत्पाक्षपाक्षये पुनः संवृतपात्राणि रात्राविव बभुस्तदा इमानि मुखपद्मानि नियतं मत्तषट्पदाः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः इति वामन्यत श्रीमानुपपत्या महाकपिः मेने हि गुणतस्तानि समानि सलिलोद्भवैः सा तस्य शुशुभे शाला ताभिस्त्रीभिर्विराजिता शरदीव प्रसन्ना द्यौस्ताराभिरभिशोभिता स च ताभिः परिवृतः शुशुभे राक्षसाधिपः यथा ह्युडुपति श्रीमांस्ताराभिरिव संवृतः याश्च वन्तेऽम्बरात्ताराः
पुण्यशेषसमावृताः इमास्ताः सङ्गताः कृत्स्ना इति मेने हरिस्तदा ताराणामिव सुव्यक्तं महतीनां शुभार्चिषां प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम् व्यावृत्तकचपीनस्रक्प्रकीर्णवरभूषणाः पाणव्यायामकालेषु निद्रोपहतचेतसः व्यावृत्ततिलकाः काश्चिदुद्भ्रान्तनूपुराः पार्श्वे गलितहाराश्च काश्चित् परमयोषितः जानकीकान्तस्मरणं जय जय राम राम।